अथ श्रीशनिस्तोत्रम्। श्रीगणेशाय नमः। विनियोगः। अस्य श्रीशनैश्चरस्तोत्रमन्त्रस्य दशरथ ऋषिः शनैश्चरो देवता त्रिष्टुप्छन्दः। शनैश्चर प्रीत्यर्थे जपे पाठे च विनियोगः। दशरथ उवाच पूर्णोऽन्तकोरोद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरिः। नित्यं स्मृतो यो हरते च पीडाम् तस्मै नमः श्रीरविनन्दनाय। तस्मै नमः श्रीरविनन्दनाय। सुरासुराः किं पुरुषो रजेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्राः पशवो मृगेन्द्राः वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशाः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्मांशगुणान्नदानैः लोहेन नीलाम्बरदानतो वा प्रीयातिमन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायाम् यो योगिनां ध्यानगतोऽपि सूक्ष्मः तस्मै नमः श्रीरविनन्दनाय। तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्टः तदीयवारे स नरः सुखी स्यात्। गृहात् गतो यो न पुनः प्रयाति तस्मै नमः
श्रीरविनन्दनाय तस्मै नमः श्रीरविनन्दनाय स्रष्टा स्वयं भूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्त्रिधारे यजुस्साममूर्तिः तस्मै नमः श्रीरविनन्दनाय तस्मै नमः श्रीरविनन्दनाय शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः इति श्री शनैश्चरस्तोत्रं सम्पूर्णम्।